मृत्पदमम् आसनम् दद्यात् सहस्रारच्युतामृतै पाद्यम् चरणयोर्दद्यात् वनस्त्वर्घ्यम् निवेदयेत् तेनामृतेनाचमनीयम् स्नानीयम् तेन च स्मृतम् आकाशतत्त्वम् वस्त्रम् स्यात् गन्धः स्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधाम्बुधिः अनाहतध्वनिर्घण्टा वायुतत्त्वं च चामरं सहस्रारं भवेच्छत्रं शब्दतत्त्वं च गीतकम् नृत्यम् इन्द्रियकर्माणि चाञ्चल्यम् मनसस्तथा सुमेखलाम् पद्ममालाम् पुष्पन्नानाविधम् तथा अमायाद्यैर्भावपुष्पैरर्चयेत् भावगोचरम् अमायम् अनहङ्कारम् अरागम् अमदम् तथा अमोहकम् अदम्भम् च अद्वेषाक्षोभकौ तथा अमात्सर्यमलोभम् च दशपुष्पम् विदुर्बुधा अहिंसा परमम् पुष्पम् पुष्पमिन्द्रियनिग्रहः दया पुष्पम् क्षमा पुष्पम् ज्ञानपुष्पम् च पञ्चमम् इति पञ्चदशै भावपुष्पै सम्पूजयति शिवा।